ನಮಸ್ಕಾರ ಎಲ್ಲರಿಗೂ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ದ ಚಾನಲ್ ಮಹಾಶಿವರಾತ್ರಿ ಹಬ್ಬದ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಶಿವರಾತ್ರಿ ಹಬ್ಬನ ಆಚರಿಸ್ತೇವೆ ಅಂತ ಹೇಳಿ ನಿಮಗೆಲ್ಲರಿಗೂ ಗೊತ್ತಿದೆ ಲಾಸ್ಟ್ ಇಯರ್ ಕೂಡ ನಾನು ಬ್ಲಾಗನ್ನು ಹಾಕಿದೆ ಅದರಿಂದ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಸಣ್ಣ ಸಣ್ಣ ಮೂರು ಶಿವಲಿಂಗ ಇದೆ ಸೊ ಇವರು ಏನು ಮಾಡ್ತಾರೆ ಅಂತ ಹೇಳಿದ್ರೆ ಬೆಳಿಗ್ಗೆ ರುದ್ರಾಭಿಷೇಕ ಮಾಡ್ತಾರೆ ನಾನೀಗ ದೇವರ ಕೋಣೆಯನ್ನು ಕ್ಲೀನ್ ಮಾಡಿ ಶಿವಲಿಂಗವನ್ನು ತೊಳೆದು ಇಡ್ತೇನೆ ಅದರ ನಂತರ ಇವರಿಗೆ ರುದ್ರಾಭಿಷೇಕ ಮಾಡಲಿಕ್ಕೆ ಹೆಲ್ಪ್ ಮಾಡ್ತೇನೆ

गोवंदय नृषम श्रीदराय पद्मनाय नावाजुम्दान्मा मचुता उपेन्द्राय हरे नमो श्री हरकृष्णाय नम न्यूनाति दुष प्राईश्चिता नम्जप हमकी ओम मच्चुताय नोम अंताय नमोम गोविंदय नम ओम अच्छुतानंद गोविंद ओम अच्छुतांद गोवंद ओम अच्छुतांद गोवंदम श्रीराम जय राम जय जय राम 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 श्रीराम जय राम उवामि तत्पद करुनि समगे सदा सुमंगलवान सदा सुमंगलवान सदा सुमंगलवान सदा सुमंगलवान शास्त्रोक्तं तत्पदं परं कृत्वा जयमस्तु

के गोविन्द गोविन्द आगमार्तन्तु देवानां गमनार्थन्तु रक्षतां वन्दे तत्र देवताक्वान् नलाञ्चनं प्रातः स्मरामि भवभीतहरं सुरेशं गङ्गाधरं वृषभवाहनमुम्बिकेशं कण्ड्वाङ्गशूलवरदाभयहस्तमेषं संसाररोगारमौषधमद्वितीयं लोकत्रे गुरुस्तस्मै दद्यादात्मपदं हरिः प्रातः स्मरामि भवभीतहरं सुरेशं गङ्गाधरं वृषभवाहनमुम्बिकेशम् रण्वांगशूलवरदा बैहस्तमीश संसाररोगहरमो श्वित उत्तरायणे शिशिर धृतौ मघमस कृष्णपक्षत्रोद बुधवासर पोक्तम श्री विशिषायां पुण्युम्ध्वाचाराण्यमलवासुनक्रीपुन क्षेरात्रिशाही श्री विष्णु प्रेरणा श्री विष्णु प्रीक्षम अद शंकुमुद्रा

अहम मिवरुणो भी बर्म्य हहमे इंद्राग्नी अहमश्व अहं सोम महसिम्य हहम तुष्टारमुतपूषाण भगम्मा अहम दद्रविणमह विश्मते सुप्रा यजमाय शुनवते अहम रात्रे संगमनी चिकीतुषी प्रथमा यं तेव्यदुर भूरस्तत्र भूरयावेशयत्मा शिवात्मा श्रीरुद्रूप ध्या शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः आदित एव तीर्थे ज्ञात्वा उदेत्येषु चिप्रयातो ब्रह्मचार्य शुल्कवासदेवाभिमुखस्थित्वा आत्मादिदेवता स्थापयेत् प्रजनने ब्रह्मास्तिष्ठतु पादयोर्विष्णुः तिष्ठतु हस्तयो तयोर्वायुस्तिष्ठतु नयनशोचन्द्रादित्यौ तिष्ठेतां कर्णयोरश्विनौ तिष्ठेतां ललाटेरुद्रस्तिष्ठन्तु मूर्धादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयोः शिवाशङ्करोतिष्ठेतां सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वात्मग्निर्ज्वाला माला परिवृतस्तिष्ठतु सर्वाषु सर्वा देवता यथास्थन ठंकू कृते अमृत ब्रह्मणि वायुर्मे प्राणेशुत प्राणो हृद हृदय अहमते अमृत नमस्ताम्रा चारुणा चम शंघा च पशुपत च नम च भीमाय च नमो अग्रेवधा चूरेवधायम हंत्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताय चमश शंभव चमयो भव चम शंकराय च मयस्कराय च शिवाय च शिवतराय च च कूल्याय च नम पार्याय च वार्याय च नम प्रतरणाय च चोत्तरणाय च नम आतार्याय चालाद्याय च चा, नम शष्प्याय च फेन्याय च नमस्य कत्याय च प्रवाह्याय चे अन्धसस्पते दरिद्रन्नीलोहिता येषां पुरुषाणामेषां मा भेर्मारो किञ्चि नाम याते रुद्रशिवातनुरघोरापापकाशि शिवा रुद्रस्य विशितयानो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिनीक्षयद्वीराय प्रबरा महेमतिम्म यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम्म मृडानो रुद्रस्तवानो मयस्कृतिक्षयद्वीराय नमसा विधेमते यचञ्चयोश्च मनुराय देपिता तदश्याम तव रुद्रप्रणीतौ शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभासितशोभितलिङ्गं जन्मज दुःखविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् सर्वसुगन्ध सुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तप्रणमामि सदाशिवलिङ्गं कनकमहामणि भूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्ष तत्रणमामि सदा सदाशिवलिङ्गम् बाल्यर्दचन्द्र मातिशुभ्रगङ्गा बालि अर्धचन्द्र मातिशुभ्रगङ्गा लिम्पिले सर्वाङ्गिता भस्म लिम्पिले सर्वाङ्गिता भस्म

त्वां गणपतिं भवामहे कविं कवीनामपुमश्रवस्त्रं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्तत आनः शृण्वन्नो जगिस्सीदसाधनम् ॐ श्रीमहागणपतये नमः प्रणो देवी सरस्वती वाचेभिर्वाजी हरिपुरो रिश्वस्यरिहतः वेदा ये अध्यासते ॐ श्रीवेदपुरुषाय नमः श्रीगुरुभ्यो नमः हरिः ओनि च पापानि सन्मान्तराणि कृतानि च तानि तानि विनश्यन्ति प्रदक्षिणं पदे पदे ಪೂಜೆಯೆಲ್ಲ ನಿರ್ವಿಘ್ನವಾಗಿ ಮುಗಿಯಿತು ಯಾವುದೇ ಪೂಜೆಯನ್ನು ಮಾಡಲಿ ದೇವರ ಆಶೀರ್ವಾದ ಎಷ್ಟು ಮುಖ್ಯವೋ ನಮ್ಮ ಹಿರಿಯರ ಆಶೀರ್ವಾದವೂ ಸಹ ಅಷ್ಟೇ ಮುಖ್ಯ ಅಂತ ಹೇಳ್ತಾರೆ ನಮ್ಮ ಪೇರೆಂಟ್ಸ್ಗೆ ಮುಖತಃ ಇಲ್ಲಿಗೆ ಬಂದು ಪೂಜೆಯಲ್ಲಿ ಭಾಗಿಯಾಗಲಿಕ್ಕೆ ಸಾಧ್ಯ ಇಲ್ಲ ಅದಕ್ಕೆ ವೀಡಿಯೋ ಕಾಲ್ ಮುಖಾಂತರ ಅವರಿಗೆ ಕಾಲ್ ಮಾಡಿ ಅವರ ಆಶೀರ್ವಾದವನ್ನು ತಗೊಂಡ್ವಿ ವೈ ವೈ आनी है जमरे शिवरा करते हां हां टच मानिक परोज कलान होते सर हां चंदा एक के पान में ओए भाई एक पान में मिलो पत्र में है ಮಾಡಬೇಕು ಇವತ್ತಿನ ನಮ್ಮ ಶಿವರಾತ್ರಿ ಪೂಜೆ ಮುಗೀತು ನಮ್ಮ ಶಿವರಾತ್ರಿ ಪೂಜೆಯ ವಿಡಿಯೋ ನಿಮಗೆ ಹೇಗೆ ಅನಿಸ್ತು ಹೇಗೆ ಅನಿಸ್ತು ಅಂತ ಹೇಳೋದನ್ನು ನನಗೆ ಕಮೆಂಟ್ ಬಾಕ್ಸಲ್ಲಿ ಹೇಳಿ ನಿಮಗೆ ಈ ನನ್ನ ವಿಡಿಯೋ ಇಷ್ಟ ಆಗಿದ್ದರೆ ನನ್ನ ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಕಮೆಂಟ್ ಮಾಡಿ ನಾನು ನಿಮಗೆ ಏನು ಸಿಗ್ತೇನೆ ನನ್ನ ಮುಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ಅಲ್ಲಿ ತನಕ ಟೇಕ್ ಕೇರ್ ರಾಮ್ ರಾಮ್